चारुचम्पकवर्णाभां सर्वाङ्गसुमनोहरां नागेन्द्रवाहिनीं देवीं सर्वविद्याविशारदाम् नमः सिद्धिस्वरूपायै वरदायै नमो नमः। नमः कश्यपकन्यायै शङ्करायै नमो नमः। बालानां रक्षणकर्त्रै नागदेव्यै नमो नमः। नमः आस्तिकमात्रे ते जरत्कार्वै नमो नमः। तपस्विन्यै च योगिन्यै नागस्वस्रे नमो नमः। साध्वै तपस्यारूपायै शम्भुशिष्ये च ते नमः। इति ते कथितं लक्ष्मी मनसायास्तवं महत्। यः पठति नित्यमिदं श्रावयेद्वापि भक्तितः तस्य सर्पभीतिर्वै विशोप्यमृतं भवति। वंशाजानां नागभयं नास्ति श्रवणमात्रतः।